अश्वः शम्भुकः च। एकदा एकः अश्वः कस्मिंश्चित् वने अवसत्। सः आत्मनि गर्वितवान्। सः चिन्तितवान्, मत्तपेक्षया कोऽपि वेगेन धावितुं न शक्नोति इति। सः एकं मन्दं चलन्तं शम्भूकं दृष्टवान्। सः शम्भूकस्य अपमानं कुर्वन् एवम् उक्तवान्, किं भवान् मया सह स्पर्धां करोति वा? शम्भुकः कुपितः अभवत्। अस्तु, रविवासरे आमां कुर्वः इति अवदत् शम्भूकः। शम्भूकः गृहं गत्वा सर्वान् शम्भूकान् एतं विषयं चर्चितुम् आहूतवान्। सः सर्वान् स्पर्धायाः विषये अवदत्। ते अश्वं जेतुम् एकम् उपायम् अकुर्वन्। सर्वे शम्भूकाः समानं दृश्यन्ते, एतस्मात् कारणात् ते अश्वं भ्रमितुं निश्चयं कृतवन्तः। रविवासरे यदा स्पर्धायाः आरम्भः अभवत् तदा सर्वे शम्भूकाः आरम्भरेखायाः आरभ्य अन्तिमरेखापर्यन्तं गूहन्तः तिष्ठन्ति स्म। स्पर्धा आरभत। अश्वः किञ्चित् दूरम् अधावत्, ततः अधः अपश्यत्। सः अग्रे शम्भूकम् अपश्यत्। सः तस्य वेगम् अधिकं कृतवान्, परन्तु शम्भूकः तथापि अग्रे आसीत्। इदानीम् अश्वः इतोपि वेगेन धावितवान्। तेन बहु प्रयत्नं कृत्वापि शम्भूकः अग्रे एव आसीत्। अन्तिमे अश्वः स्पर्धाम् अत्यजत्। अस्तु, अहं पराजितः, भवान् जितः इति अवदत् विनीतः अश्वः। सन्तुष्टः शम्भूकः एवं चिन्तितवान्, समये बुद्ध्याः उपयोगः कर्तव्यः, न तु बलस्य।